गुरुवंड गोत्रोद्भवस्य गुरुवंड सिद्धया
नामधेयस्य अनिल नामधेयस्य शीला नाम्याः सहकुटुम्बस्य पशुनील गोत्रोद्भवस्य तमनान्यः राजू नामधेयस्य माधवी नाम्याः अक्षिता अंजलि भवस्य जयपाल रेड्डी नामधेयस्य अनिता नाम्याः गोत्रोद्भवस्य वीरणी नामधेयस्य धर्मपत्नीं श्यामला नामकुटुम्बस्य चिरकुंडल गोत्रोद्भवस्य वेंकटय नामधेयस्य पद्ममा नाम्याः चंद्रशेखर नामधेयस्य पावनोद्भवस्य तिरुपति रेड्डी नामधेयस्य धर्मपत्नीं रजिता नाम्याः चिरंजीविनः धर्मपत्नीं ललिता नाम्याः चिरंजीविनः विवेकानंद नामधेयस्य लावण्य नाम्याः सहकुटुम्बस्य रामचंद्र रेड्डी नामधेयस्य धर्मपत्नीं अरुणा नाम्याः गोत्रोद्भवस्य श्रीनिवास नामधेयस्य दिनेश नामधेयस्य लक्ष्मणान्याः सहकुटुम्बस्य वीरगोत्रोद्भवस्य प्रवीण कुमार नामधेयस्य ज्योति नाम्याः अश्वथ नामधेयस्य कार्तिक चंद्र नामधेयस्य सहकुटुम्बस्य नामधेयस्य वेंकट राजेश्वरी नाम्याः जयचंद्र सात्विक नामधेयस्य लहरी नाम्याः सहकुटुम्बस्य हीदेकार नामधेय गोत्रोद्भवस्य ईश्वरलाल नामधेयस्य कृष्णकुमारी नाम्याः नंदकिशोर नामधेयस्य धर्मपत्नी लक्ष्मी कविता नाम्याः सहकुटुम्बस्य रोहन नामधेयस्य सहकुटुम्बस्य पशुनील गोत्रोद्भवस्य श्रीवत्स गोत्रोद्भवस्य शेषाद्रि नामधेयस्य संगीता नाम्याः लोकनाथं नामधेयस्य हर्षवर्धन नामधेयस्य मणिवर्धन नामधेयस्य किरण कुमार